Jai Gurudev students, welcome back to Bhagavad Gita chanting. Yes, shall we start students? Let us join our hand, chant Om for 3 times. श्रीमद्भगवद्गीता द्वितीयोऽध्यायः सांख्ययोगः श्लोक number 63. Observe my pronunciation, then you have to repeat after me. Shloka number 63. क्रोधात् भवति सम्मोहः. Repeat children. सम्मोहात् स्मृतिविभ्रमः. क्रोधात् भवति सम्मोहः. सम्मोहात् स्मृतिविभ्रमः. स्मृतिभ्रंशात् बुद्धिनाशो. बुद्धिनाशात् प्रणश्यति. स्मृतिभ्रंशात् बुद्धिनाशो. बुद्धिनाशात् प्रणश्यति. Yes, once again, same shloka, shloka number 63. क्रोधात् भवति सम्मोहः. सम्मोहात् स्मृतिविभ्रमः. Repeat children. स्मृतिभ्रंशात् बुद्धिनाशो. बुद्धिनाशात् प्रणश्यति. Yes, shloka number 64. रागद्वेषवियुक्तैस्तु. विषयानिन्द्रियैश्चरन्. रागद्वेषवियुक्तैस्तु. विषयानिन्द्रियैश्चरन्. आत्मवश्यैर्विधेयात्मा. प्रसादमधिगच्छति. आत्मवश्यैर्विधेयात्मा. प्रसादमधिगच्छति. Once again, same shloka, shloka number 64. रागद्वेषवियुक्तैस्तु. विषयानिन्द्रियैश्चरन्. आत्मवश्यैर्विधेयात्मा. प्रसादमधिगच्छति. Yes, good. Next, shloka number 65. प्रसादे सर्वदुःखानां.
हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। Yes, once again, same shloka, shloka number 65. प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते. Yes, good. Next to shloka number 66. नास्ति बुद्धिरयुक्तस्य. Repeat, children. न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्. न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्. Yes, once again, same shloka, shloka number 66. नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्. Yes, good students. Today we practice shloka number 63, 64, 65 and 66. Keep on practice. See you in next class. Jai Gurudev.